ॐ अरुणाचलेश्वराय नमः दशनादप्रसदसि जनानात् कमलालये काश्यां तु मरणान्मुक्तिः स्मरणादरुणाचले करुणापूरितापाङ्गं शरणागतवत्सलम् तरुणेन्दुजटामौलिं स्मरणादरुणाचलम् समस्तजगदाधारं सच्चिदानन्दविग्रहं सहस्ररतसोपेतं स्मरणादरुणाचलं काञ्चनाप्रतिमाभासं वाञ्छिता दाफलप्रदं मां चरक्षासुराध्यक्षं स्मरणादरुणाचलं बद्धचन्द्राजटाचूटमर्दनारीकलेबरं वर्धमानाधयाम्बोधिं स्मरणादरुणाचलम् काञ्चनाप्रतिमापासं सूर्यकोटिसमप्रभं बद्धव्याघ्रपुरी ध्यानं स्मरणादरुणाचलम् शिक्षया किल रक्षया किल भक्तानां स्मरणादरुणाचलम् अष्टभूतिसमायुक्ता मिष्टकामाफलप्रदं शिष्टभक्तिसमयुक्तान् स्मरणादरुणाचलम् विनया विष्णुब्रह्मेन्द्रसेवितं विमलारुणपादाब्जं स्मरणादरुणाचलं मन्दारमल्लिकाजाति कुन्दचम्पकपङ्कजै इन्द्रादिपूजितां देवीं स्मरणादरुणाचलम् सम्पत्करं पार्वतीशं सूर्यचन्द्राग्निलोचनं मन्दस्मितमुकाम्बोजं स्मरणादरुणाचलम् इति श्री अरुणाचलाष्टकं सम्पूर्णम् <laughs>